प्रपद्ये मनोजजु प्रपद्ये सामप्राणं प्रपद्ये चक्षुश्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुखो हृदयस्य मनसो वातित्रेण्णं बृहस्पतिर्मे तद्दधातु शन्नो भवतु भुवनस्य यस्पतिः भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। कयानश्चित्र अभुवदूति सदा वृथा सखा कयाश्च तिष्ठया वृता कस्त्वा सत्यो मदानां मग्गु इष्टो मत्सदन्धसाः दृढाचिदा रुजेवसु अभिखुना सखीना मविताजरित्रेणां शतं भवास्युतिभिः कया त्वन्न ऊत्या विप्रमन्दसे व्रेखन् कया स्तोत्रेभ्य आभर इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदे शञ्चतुःपदे शन्नो मित्राः शं वरुणः शन्नो भवत्वर्यमा शन्नो इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वातः कवताग्मुशन्नस्तपतु सूर्यः शन्नः कनिक्रदद्देवः पर्जन्यो अभिवरेखतु अहानिशं भवन्तु नः शग्गुरात्रिः प्रतिधीयतां शन्न इन्द्राग्नि भवतामवोभिः शन्न इन्द्रावरुण रातहव्या शन्न इन्द्र पूषणवाजसातौ शमिन्द्र सोमासुविता यशञ्जोः शन्नो देवी रभिष्टय आपो भवन्तु पीतये शञ्जोरभिस्रवन्तु नः स्यो न पृथिवीनु भवान् रक्षराशिवेशनि यच्छानः शर्म सप्रथाः आपोहिष्ठा मयो भुवस्तान ऊर्जे
दधातनो महेरणाय चक्षसे यो वा शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनयथा च नः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधया शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृतेर्गुहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे ऋते दृग्गुहमाजोक्ते सन्दृशिजीव्या संयोक्ते सन्दृशिजीव्यासम् नमस्ते हरसे शोचिखे नमस्ते अस्वर्चिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यग्गुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैक्नवे नमस्ते भगवन्नस्तु यतः स्वाहा समीहसे यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान आप ओषधयः सन्तु दुष्मित्रियास्तस्मै ये वाली लगेगा नहीं? हाँ या लगेगा वो अलग उठेगा फिर सन्तु योऽस्मान् द्वेष्टिजं च वयं विक्मः तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदाः शतं जीवेम शरदाः शतगुं शृणुयाम शरदाः शतं प्रब्रवाम शरदाः शतमदीनाः स्याम शरदाः शतं भूयश्च शरदाः शतात् सद्गुरुदेव भगवान की जय नित्यानंदेश्वर महादेव की जय।